इस कार्यक्रम के पुण्यार्जक हैं श्री 1008 श्री दिगंबर जैन ज्ञानोदय महाअतिशयकारी तीर्थ क्षेत्र नारेली अजमेर राजस्थान। ज्ञानोदय तीर्थ क्षेत्र की जो बात की तो कई बच्चों ने सबने ज्ञानोदय तीर्थ क्षेत्र तो वैसे ही अंतरराष्ट्रीय क्षेत्र स्वतः ही है। और जब से मुनि सुव्रतनाथ भगवान आए हैं, पहला संसार का तीर्थ क्षेत्र है जो प्रतिष्ठा के पहले ही महा अतिशयकारी बन गया। जय हो। प्रतिष्ठा के पहले हर क्षेत्र प्रतिष्ठा होती है, प्रतिष्ठा के बाद फिर वर्षों निकलते हैं, फिर अतिशय बनता है। ज्ञानोदय की अभी प्रतिष्ठा हुई नहीं है। और संसार का सबसे बड़ा अतिशयकारी तीर्थ क्षेत्र इस समय ज्ञानोदय तीर्थ है। संसार का कह रहा हूं अतिशय में, क्योंकि सबसे बड़ी ऊर्जा और शक्तिमान भूगर्भ से प्राप्त मुनि सुव्रतनाथ भगवान ज्ञानोदय तीर्थ क्षेत्र नारेली में विराजमान। आज संसार की जितनी भी मूर्तियां हैं, सभी मूर्तियों से शक्तिमान, ऊर्जावान, अतिशयकारी मूर्ति इस समय ज्ञानोदय तीर्थ क्षेत्र में विराजमान है। और जब संसार की सबसे बड़ी अतिशयकारी एनर्जी वाली मूर्ति है और उस मूर्ति की तुम सेवा करते हो, तो इसे यानी इतना कि संसार की सारी मूर्तियों की सेवा करना और ज्ञानोदय की एक मुनि सुव्रतनाथ की सेवा करना बराबर है। जय हो। संसार में जितनी मूर्तियां हैं सबकी सेवा एक तरफ निकाल लीजिए और ज्ञानोदय की अकेली मूर्ति की सेवा, सारी मूर्तियों पर अभिषेक करना संसार में और ज्ञानोदय तीर्थ क्षेत्र की मूर्ति का अभिषेक, सारे तीर्थ क्षेत्रों की शांति धारा करना और ज्ञानोदय तीर्थ क्षेत्र के मुनि सुव्रतनाथ भगवान की शांति धारा करना, ये कितना बड़ा महान अतिशय। यानी सबसे ज्यादा ताकत एनर्जी उसके पास है। सारे तीर्थों की मूर्ति की शांति धारा कर ली, सारे तीर्थों, और एक शांति धारा मुनि सुव्रतनाथ ज्ञानोदय तीर्थ क्षेत्र नारेली अजमेर की तो वो उसकी बराबर की ताकत रखती है, बल्कि उससे भी कई गुनी ताकत रखती है। ह्रीं श्रीं क्लीं ऐं अर्हं बं मं हं शं तं पं बं बं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमोरते भगवते श्रीमते पवित्र तल्जनचति स्वाहा तीर्थोत्तम भवै नीरै क्षीरवादिरूपकै स्नप्यामि सुजन्माप्ताञ्जनान् सर्वार्थ सिद्धितान्। ओम ह्रीं श्री विश्वादि वीरांतान् जल स्नापमिति स्वाहा। ओम ह्रीं श्री विश्वादि वीरांतान् जल स्नापमिति स्वाहा। ओम ह्रीं श्री विश्वादि वीरांतान् जल स्नापमिति स्वाहा। सकल भुवननाथम तब जिनेन्द्रम सुरेन्द्रै रविष्माप्तम स्नातकम स्नापय यद्विश्वाराविन्द्रा प्रधात भुक्ति सन्मुक्ति लक्ष्मी। ओम ह्रीं श्री विश्वादि वीरांतान् जल स्नापमिति स्वाहा। ओम ह्रीं अरं स्वेद्रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जनिष्पामति स्वाहा। ओम ह्रीं अरं मलमूत्रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जनिष्पामति स्वाहा। ओम ह्रीं अरं हितमित वचन सहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जनिष्पामति स्वाहा। ओम ह्रीं अरं अतुलबल विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जनिष्पामति स्वाहा। ओम ह्रीं अरं श्वेत रक्त विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जनिष्पामति स्वाहा। ओम ह्रीं अरं अष्टाधिक सहत लक्षण विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जनिष्पामति स्वाहा। ओम ह्रीं अरं समचतुः संस्थान विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जनिष्पामति स्वाहा। ओम ह्रीं अरं वज्रवशम नारसहनन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जनिष्पामति स्वाहा। ओम ह्रीं अरं स्वेच्छता विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जनिष्पामति स्वाहा। ओम ह्रीं अरं आकाश गमन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जनिष्पामति स्वाहा। ओम ह्रीं अरं चतुर्मुख विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जनिष्पामति स्वाहा। ओम ह्रीं अरं दया दृष्टि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जनिष्पामति स्वाहा। ओम ह्रीं अरं उपसर्ग रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जनिष्पामति स्वाहा। ओम ह्रीं अरं कमलाहार रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जनिष्पामति स्वाहा। ओम ह्रीं अरं संपूर्ण कला विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जनिष्पामति स्वाहा। ओम ह्रीं अरं नक्केश वृद्धि रहित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जनिष्पामति स्वाहा। ओम ह्रीं अरं अपलक दृष्टि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जनिष्पामति। स्वाहा। ॐ ह्रीं अरं छायारहित विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं सर्वभाषा विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं मैत्री भाव विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं दिशा निर्मलता विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं निर्मल आकाश विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं सर्व ऋतु फलित विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं निर्मल भूमि विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं स्वर्ण कमल विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं सुगंधित पवन विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं जय ध्वनि विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं गंधोदक वृष्टि विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं कंटक भूरहित विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं पंच आश्चर्य विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं धर्म चक्र विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं अष्टमंगल विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं अशोक वृक्ष विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं सिंहासन विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं भामंडल विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं छत्रत्रय विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं चतुष्षष्टि चामर विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं पुष्प वृष्टि विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं दुन्दुभि विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं दिव्य ध्वनि विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अनंत ज्ञान विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अनंत दर्शन विशेषणयुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं दूरघ्राणत्व बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं दूरदर्शित्व बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं दूर श्रवणत्व बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय झं स्वामति नमः। स्वाहा। ॐ ह्रीं अरं दश पूर्वित्व बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं चतुर्दश पूर्वित्व बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं अष्टांग महानिमित्त बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं प्रत्येक बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं प्रज्ञा श्रवणत्व बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं बाधित्य बुद्धिरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं अणिमा विक्रियानिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं महिमा विक्रियानिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं लघुमा विक्रियानिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं गरिमा विक्रियानिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं प्राप्ति विक्रियानिद्युक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं पराक्रम विक्रियानिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं ईशत्व विक्रियानिद्युक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं वाशित्व विक्रियानिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अप्रतिघात विक्रियानिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अंतर्ध्यान विक्रियानिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं कामरूप विक्रियानिद्युक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं नवस्थलगामि चाणिद्युक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं जलचारण क्रियानिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं जङ्घाचारण क्रियानिद्युक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं फल पुष्पत्र चाणिद्युक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं अग्निधूम चारण क्रियानिद्युक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं मेघधारा चाणिद्युक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं तन्तु चारणिद्युक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं ज्योतिषारण क्रियानिद्युक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं मरुच्चारण क्रियानिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं दीप्त तपरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं तप्त तपरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं महातपरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अरं घोर तपरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। झं स्वामति स्वाहा। ॐ ह्रीं अरं घोर पराक्रम तपरिद्युक्त श्री मनुष्यनाथ जनेन्द्राय झं नमः। स्वामति स्वाहा। ॐ ह्रीं अघोर। ब्रह्मचरित प्रद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम मनवचनकाय त्रियुग बलद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम छैल औषधियुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। स्वाहा। ओम ह्रीं आमर्ष औषधियुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम जल औषधियुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम मल्ल औषधियुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम विप्रस औषधियुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम सर्व औषधियुक्त श्री मनुष्यनाथ जनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम मुख निर्विसृद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम दृष्टि निर्विसृद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम असि विसृद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम दृष्टि विसृद्युक्त श्री मनुष्यनाथ जनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम क्षीर स्राविर श्री मनुष्यनाथ जनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम मधुस्राविर श्री मनुष्यनाथ जनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम अमृतस्राविर श्री मनुष्यनाथ जनेन्द्राय नमः। स्वाहा। ओम ह्रीं मरम सर्पी स्राविर श्री मनुष्यनाथ जनेन्द्राय नमः। स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमर्ते भगवते श्रीमते। ॐ ह्रीं क्रों मं पापं खण्डय खण्डय जय जय दय दय पच पच पाचय पाचय। ॐ नमो अर्हं झं झिं छिं हं सा झं वं ह्रा या शा छां छीं छूं छे छै छौं चौं छौं छौं छं छा छीं ह्रां ह्रीं ह्रूं ह्रीं ह्रौं ह्रों ह्रों ह्रं ह्रा द्रां द्रीं द्रावै द्रावै नमोरति भगवते श्रीमते ठाठ। अस्माकं भारतवर्ष में जितने आचार्य मुनि आर्यका छुल्लक छुल्लिका संघ है, समस्त आरोग्यार्थम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु सहायमस्माकं कार्य सिद्धार्थम सर्वार्थम श्रीमद्भगवत अर्ह सर्वक परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठ श्रीमान विजय कुमार जी, श्रीमती राजकुमारी जी, श्रीमान राजेश जी, श्रीमती रीता जी, राहुल जी, श्रीमती रुति जी, श्रीमती प्रियंका जी, निशु जी, आदि जी, बासु जी, पीहू जी, देवांश जी, पड़ावाला परिवार, सागर निवासना पूरे परिवार सुख शांति समृद्धि आरोग्यता की बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ श्रीमती त्रिशला जी, विपुल जी, निधि जी, गार्गी जी, अलीगढ़ परिवार के लिए मंगलशम विशाल जी, प्रिया जी, वृद्धिश्री जी और लोक्या जी, आराध्यमणि जी, जिन विजय जी, स्वाति जी, जिना जी, कयानमणि जी, मोनिका जी, देव जी, काव्य जी, समस्त परिवार श्रेष्ठी प्रेमचंद जी, करण जी, अभिषेक जी, आरुषि जी, सानवी जी, कनिष्का जी, अजमेरा परिवार मुंबई के लिए बहुत बहुत मंगलमय शुभकामना। श्रावक श्रेष्ठ पारुल पारिधि जैन विवाह वर्षगांठ की बहुत बहुत मंगलमय लखनऊ प्रतिमाधारी चमेली बाई जी बड़कुल आरोग्यार्थम पनागर निवासना सुहेल जैन पत्नी मयूर जैन कमल जैन समस्त परिवार खांदू कॉलोनी बांसवाड़ा निवाना प्रियम जैन शशि जैन महेंद्र जैन कपिल जैन आगरा सिंगापुर निवास परिवार शुभकामना। अनिक जैन के जन्मदिन की मंगल शुभकामना। शांति देवी जी पाटोदी पत्नी प्रेमचंद जी पाटो समस्त परिवार दोसा निवासना संतोष जी जैन अलका जैन संजीव जैन मेघा जैन रितिका जैन मुजफ्फरनगर पूरी कृष्णपुर निवास समस्त परिवार शुभकामना। बिमला देवी जी पत्नी प्रकाश जैन प्रवीण जैन मीना जैन रक्षत जैन महेंद्र जैन सोनू जैन कुमारी अक्षिता जैन समस्त परिवार सुखाली इंदौर के लिए मंगल शुभकामना। नेमचंद जी जैन गीता जैन कुलभूषण जैन विद्युत जैन सौरभ जैन सेटल जैन वाणी जैन दिल्ली निवासना समस्त परिवार श्री शांति भट्टारक पाद प्रसादा सद्धर्म श्री बलायु आरोग्यैश्वर्य अभिवृद्धिरस्तु सद्धर्म सशिष्य परस्वर्ग प्रसन्तुनः। ओम वृषभद श्री वर्धमान पर्यंत चतुर्विंशत्यरंत भगवंत सर्वज्ञ परमंगल नाम दया समस्त शांतिहार परिवारी मित्रचा सिद्धिं तनवंतु सद्धर्म कार्य मित्रचा सिद्धिं प्रच्छन्तुनः। ओम नमरते भगवते श्रीमते श्रीमत् पासितंकराय श्रीमद् रत्नतरुपाय दिव्य तेजोमूर्तय प्रभा मंडल मंडिताय द्वादश गण सहिताय चतुष्टय सहिताय समोसरण केवल ज्ञान लक्ष्मी शोभिताय अष्टादशोश्रिताय षट्चत्वारि गुण सहिताय परमेष्टि परम पवित्राय सम्यक ज्ञान स्वयं वे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोकमही व्याप्त अनंत संसार चक्र परिमर्दनाय अनंत ज्ञान दर्शनी सुखदाय त्रिलोक शंकराय सत्य ज्ञानाय सद्वर्मणे धृत फलामंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख चतुर संगोप सर्ग विनाशनाय घाति कर्म शंकराय अजराय अस्माकं श्रावक श्रेष्ठ श्रीमान विजय कुमार जी श्रीमती राजकुमार जी राजेश जी श्रीमती रीता जी राहुल जी श्रीमती रुचि जी श्रीमती प्रियंका जी निशु जी आदि जी बासु जी पीहू जी देवान जी पड़ावाला परिवार सागर के लिए बहुत बहुत मंगल परिवार सुख शांति समृद्धि आरोग्यता की मंगल श्रेष्ठ श्रीमती त्रिशला जी विपुल जी निधि जी गार्गी जी विशाल जी प्रिया जी वृद्धि श्री जी लोकिया जी आराधमणि जी जिन विजय जी स्वाति जी जिनाया जी ज्ञानमणि जी मोनिका देव जी समस्त परिवार। वो काव्या जी अजी समद अलीगढ़ परिवार शुभम श्रेष्ठी प्रेमचंद जी करण जी अभिषेक जी अरुषि जी सानवी जी कनिष्का जी मयूर जी रोहित जी आरव जी गुणमाला जी लोकेंद्र जी मुंबई परिवार के लिए बहुत बहुत मंगल शुभकामनाएं। पारुल परिधि जी लखनऊ विवाह वर्षगांठ की श्रीमती दशपत्माधारी श्रीमती चमेलीबाई जी बड़कुल आरोग्यार्थम शिक्षार्थम सुहेल जैन पत्नी मयूर जैन कोमल जैन समस्त खानदुकान निवासवाण प्रियम जैन शशि जैन महेंद्र जैन कपिल जैन आगरा सिंगापुर निवास अनिक जैन के जन्मदिन की शुभकामना। शांति देवी जी पांडोदी प्रेमचंद जी पांडोदी समस्त परिवार दोषा निवासना संतोष जी अलका जी संजीव जी मेघा जी रितिका जी जैन समस्त परिवार मुजफ्फर निर्गम निवासना विमला देव जी पत्नी प्रकाशन जी प्रवीण जी मीना जी रक्षा जी महेंद्र जी सोनू जी अक्षिता जी समस्त परिवार खुशहाली इंदौर सुखाली इंदौर निवासना नेमचंद जी गीता जैन कुलभूषण जैन विद्युत जैन सरोज जैन स्टल जैन वाणी जैन समस्त परिवार दिल्ली निवास समस्त तीर्थरक्षक समस्त गौरक्षक समस्त विधानकर्ता परिवार समस्त मंदिर निर्माता समस्त गोसाणता परिवार के लिए मंगलमय शुभकामना। विक्रम जैन निधि जैन अर्णव जैन आरोग्यार्थम विक्रम जी आरोग्य के लिए मंगलमय शुभकामना। व्याधिम घनंतो व्याधिम घनंतो व्याधिम घनंतो श्री जनवेश स्वाकम सेवका नाम सर्व दोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नमरते भगवते प्रक्षिणा सिद्धोस्कर्मशाय दिव्य तेजमूर्तये नमः। श्री शांतिनाथ शांतिकराय सर्वविघ्न प्रणाशनाय सर्वोपत्ति विनाशनाय सर्पर्क छत्रभद्र विनाशनाय सर्वरिष्ट शांतिकराय ओम ह्रां ह्रीं ह्रूं ह्रमुरासि अवस नमः। मम सर्वविघ्न शांतिं कुरु कुरु मम सतुष्टिं कुरु कुरु मम सपुष्टिं कुरु कुरु स्वाहा। मम कामं गति कामं वलि कामं क्रोधं पापं वैरं च अग्नि वायु भयं सर्व शत्रु विघ्नं सर्वोपसर्गं सर्वविघ्नं सर्वराज भयं सर्वचोर दुष्ट भयं सर्व सिंहादि भयं सर्व भयं सर्वदोष व्याधिं डामरं च सर्व परिमंत्रं सर्व आत्मघातं परघातं च सर्व रोगं कुक्षिरोगं अक्षिरोगं शिरोरोगं जररोगं हृदय रोगं मधुरोगं कनरोगं फंगस रोगं कैंसर रोगं लंपी रोगं समस्त रोगं च सर्व नरमारे सर्व गजस्सगो महिष्मारे सर्वासिधान विचतो गुल पत्र पुष्प फल मारे सर्व अष्टमारे सर्व क्रूर वैताल साकनी डाकनी भयाने सर्व वेदनीयम सर्व मोहनीयम सर्व वासमारे अस्माकं श्रावक श्रेष्ठ श्रीमान विजय कुमार जी श्रीमती राजकुमारी जी श्रीमान राजेश जी श्रीमती रीता जी श्रीमान राहुल जी श्रीमती रुचि जी श्रीमती प्रियंका जी निशु जी आदि जी बसु जी पीहू जी देवान जी पड़ावाला परिवार सागर के लिए बहुत बहुत मंगलम। पूरे परिवार सुख शांति समृद्धि आरोग्यता की मंगल कामना। श्रेष्ठ श्रीमती त्रिशला जी विपुल जी निधि जी गार्गी जी विशाल जी प्रिया जी वृद्धिश्री जी लोकिया जी आराधमणि जी जिन विजय जी स्वाति जी जनाया जी किनायन मणि जी मोनिका जी देव जी काव्य जी अजी समस्त अलीगढ़ परिवार श्रेष्ठी प्रेमचंद जी किरण जी अभिषेक जी आरुषि जी सानवी जी कनिष्क जी अजमेरा परिवार मयूर जी रोहित जी आरव जी गुणमाला जी लोकन जी मुंबई समस्त परिवार के लिए बहुत बहुत मंगल। समस्त तीर्थरक्षक समस्त गोरक्षक परिवार जिनका जन्मदिन उनके लिए शुभकामना, जिनकी विवाह वर्षगांठ उनके लिए शुभकामना, किसी परिवार को रोगी है दुखी किसी प्रकार से कष्ट में शीघ्र स्वास्थ्य लाभ की मंगल शुभकामना। जो भी टीवी और व्हाट्सएप के माध्यम से ज्ञानोदय की शानदार समस्त परिवार के लिए मंगलमय शुभकामना। अशुभ करजन दुखानी अशुभ करजन दुखानी अशुभ करजन दुखानी दुष्टन कतान मंत्र तंत्र दृष्टिमिष्टि छल छिद्र दोषान सर्व दुष्ट देव दाना भिन्न नह सिंह निकर दोषान सर्वाष्टकुली नागजनित विस्मयानि स्थावर जंगम रसिक सर्पादि कर दोषान सर्वपति दोषान परशत्वाटन विद्वेषन मोहन वसीकरण दोषान ओम असभ्य से दिगंबर जन ज्ञानोदय छितनारी प्रसिद्धार्थम जगत प्रसिद्धार्थम समस्त निर्वाण कानन सनन संपन्नार्थम चक्रम विक्रम सत्य तेजो बल सौर शांति पूरा पूरा सर्जीवानंदनम कुरुजनानंदनम सर्वभ्यानंदनम गोकुलानंदनम राजानंदनम रामनगर खेट करवट मट्टा पत्तानुदम संभानंदनम सर्वानंदनम कुरु स्वाहा। यस सुखम त्रिशलोकेषु व्याधि वृषम वर्जितम अभ्यम क्षौरुंग सहस्रस्तु विदयते। श्री शांतिरस्तु शिवमस्तु जयोस्तु नित्यम आरोग्यमस्तु। अस्माकं श्रावक श्रेष्ठ विजय कुमार जी श्रीमती राजकुमार जी श्रीमान राजेश जी श्रीमती रीता जी श्रीमान राहुल जी श्रीमती रुचि जी श्रीमती प्रियंका जी निशु जी आदि जी बसु जी पीहू जी देवान जी पड़ावाला परिवार सागर के लिए बहुत बहुत मंगलमय शुभकामना। तुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु गोत्र धन्नानि सदा सन्तु सद्धर्म श्री बल आयु आरोग्यैश्वर अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्रीं ऐं मर्मस्य सना विद्याण वृत्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मर्मस्य सना विद्याण वृत्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मर्मस्य सना विद्याण वृत्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मर्मस्य सना विद्याण वृत्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं ऐं मर्मस्य सना विद्याण वृत्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। आयुर्वल्ली विलासं सकल सुख फलिदल्पं धीरं वीरं सनुचित कीर्तिं शुद्धिं वृद्धिं समृद्धि प्रदुच्चै प्रतापं कांतिं शांति समाधि वृतुता जग्मामुत्वां शांतिदारा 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 संपूजकानां प्रतिपालकनतीन्द्र समान तपोधनानं देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शांति भगवत् जिनेन्द्र। इस कार्यक्रम के पुण्यार्जक थे श्री 1008 श्री दिगंबर जैन ज्ञानोदय महाअतिशयकारी तीर्थ क्षेत्र नारेली अजमेर राजस्थान।